येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। सर्वेभ्यः नमस्काराः। अतिशयितां स्तुतिं विहितवती सौम्या मद्विषये, परन्तु तस्य सत्यतः भाजनम् अहं किमस्मि इति ममैव प्रश्नः इति प्रतिभाति। अस्मिन् समारोपसमारम्भे भागं वोढुं मम महानेव सन्तोषः। समारोपसमारम्भस्याध्यक्ष्यं चोह्यतामिति प्रश्रयेण प्रार्थितोऽत्र विदुष्या सौम्ययास्म्यहम् इति लघुश्लोकः कश्चन मया गृहीतः। व्योमसंस्कृत पाठशाला संस्कृति संस्कार सेवां बहुभिः संवत्सरैः सन्तन्वति इति लोकविश्रुतमेव इदम्। उपचत्वारिंशत्सहस्रं विद्यार्थिन्यश्चात्र स्वनाम पञ्जीकृत्य नानाविषयाणाम् अध्ययनं कुर्वन्ति इत्युक्ते को वा भारतीयः न मोमुद्यते। एवञ्च 200 कक्षासरण्यः कोर्सस् अत्र प्रचलन्ति इति नायं साधारणो विषयः। 50 उत्तमाः विपश्चितः अत्र नाना ग्रन्थान् पाठयन्ति इति भाग्यमेवैतत् संस्कृताभिमानिनाम्। येषु च मध्ये प्राज्ञेषु प्रकाशन्ते विद्वन्मणयः मणिद्राविड शास्त्री सोति नागराज श्रीनिवास वरखेडी जयरामन् महदेवन् प्रभृतयः। देशस्य नाना प्रदेशेषु प्रचाल्यमानानां परीक्षाणां कृते बोधनं च अत्र सम्पद्यमानं वरीवर्ति। संस्कृतभारती चित्तूरु सुरसरस्वती संस्थान प्रभृतीनां संस्थानां परीक्षाणां कृते बोधनसौविध्यम् अत्र कल्पितं वर्तते। प्रत्यहञ्च प्रवर्धमानं लक्ष्यते पञ्जीकरणं समुत्सुकानां संस्कृतानुरागिणां न केवलं काव्यानाम् अपि तु स्तोत्राणां शास्त्राणां च बोधनमिह बुभुत्सूनां नानाविधानाम् उपयोगाय महते कल्पते एव। प्राचीना गुरुकुलपद्धतिः नाम न केवलं भाषासौष्ठवम् अपि तु तलस्पर्शी पाण्डित्यं ग्राहयति स्म जिज्ञासूनाम्। अधुनातन पाठ्यपद्धतिस्तावत् पल्लवग्राहिपाण्डित्यमेव आपादयन्ति। विद्यार्थिन्यश्च भग्नोत्साहान् भग्नोद्यमानेव विधातुं समर्था प्रवृत्तैव लक्ष्यते। यथा कृतेन संस्कृतभाषायां वा तद्गतकाव्यराशौ वा शास्त्रनिकुरुम्बे वा रुचिर्नोत्पद्येत प्रद्युत रुचिरेव निष्पाद्येत तादृशः कश्चन क्रमः अस्मान् शासितवद्भिश्च एतावत्पर्यन्तं प्रचालितः। शास्त्रेषु क्षीयमाणेषु तत्र वैमुख्ये एव जनतायां रूढमूले सञ्जाते सर्वकारेणेव सर्वं करणीयम् इति कृत्वा प्रवृत्तिपराङ्मुखे सति जनस्तोमे श्री वेङ्कटसुब्रह्मण्य प्रभृतयः केचन युवानः शास्त्रादिसंरक्षणकार्ये आत्मानं व्यापारयन्तः सर्वशब्दगुणकव्योमाभिध संस्थां प्रारभ्य सर्वान् उपकुर्वन्तः सन्तः लक्ष्यन्ते। प्राचीनपद्धतेः क्रमान् नैके नान्वीयन्ते दिवसेष्वेतेषु। असत्यपि करोना बाधे समयाभावेन वाहनजात यातायात बाहुल्य संजायमान प्रयातृनैबिड्येन क्लिश्यन्ते जनाः येषु दिवसेषु। अतो गुरुमुखेन अध्ययनं प्रागिव गुरुचरणसन्निधान तच्छुश्रूषा करणादिकं तावत् दूरतो अपास्तम्। इत्थं भूते व्यतिकरे ई कोर्स द्वारा पाठनं नाम वरप्रायं सञ्जातं समेषाम्। विजृम्भमाणायां करोनापीडायां तावत् सर्वत्रापि अध्यापनम् ईदृशयोगक्षेमभाजनम् इति तु जनानाम् अपेक्षामेव गुरुकुलपद्धतितो व्यावर्तयत्येव। एवं सति महानेव उपकारः वेङ्कटसुब्रह्मण्येन जनतायाः कृते सम्पादितः इति तस्मै तत्परिवाराय बोधकवृन्दाय च
नमस्तन्महे वयम्। प्रकृते पुनः श्रीमत्या सौम्यया असाधारणशेमुषीकया लघुसिद्धान्तकौमुदीग्रन्थस्य आदिमो भागः पाठित इति श्रुतं मया। वैदुष्यभूषितेयं विनयालङ्कृता सुशोभते। आधुनिकविज्ञाने च आङ्ग्लभाषायामपि समीचीनं ज्ञानम् आसादितवती इयं। संस्कृतभाषाज्ञानं व्याकरणशास्त्रज्ञानं च अस्याः नितरां प्रशंसनीयमेव। अनेके बोधकाः सम्यगधीतवन्तोऽपि बोधने न निपुणाः। केषाञ्चित् पुनः बोधने कौशलमस्ति, परन्तु ज्ञानमेव तत्र तत्र ऊनं लक्ष्यते। उभयत्र प्रभुत्वयुताः शिक्षकेषु अग्रगण्याः एव। आह हि कालिदासः श्लिष्टा क्रिया कस्यचिदात्मसंस्था सङ्क्रान्तिरन्यस्य विशेषयुक्ता यस्योभयं साधु स शिक्षकाणां धुरि प्रतिष्ठापयितव्य एव इति मन्ये तादृश सल्लक्षणभूषिता सौम्या इति। मन्ये च मदुक्तेः याथार्थ्यं भवन्तः सर्वे एव जानन्ति सम्यक् इति च। केनापि कथञ्चिदपि सरलीक्रियतां संस्कृतभाषा तस्याः व्याकरणं तावत् क्लिष्टमेव। तथेति मदुक्तिरिति न सम्भाव्यतां। तथा हि काशिकाकारः कषधातोः तान्ते रूपद्वयं निरूपयन् आह। कषितं कष्टमिति रूपद्वयं तत्र भवति। तत्र तदुदाहरणं ददतौ तौ वामनजयादित्यौ कष्टं व्याकरणं कषितं सुवर्णम् इति उदाहरणं ददतः। कुतस्तथा इत्युक्ते कष्टं व्याकरणम् इडागमादिव्यवस्थायाः दुर्ज्ञेयत्वात् इति हेतुपुरस्सरमेव ताभ्यां तथा प्रतिपादितम्। आरम्भे सर्वासां भाषाणां व्याकरणं कष्टमेव, तथापि संस्कृते स्थितानां काव्यानां शास्त्राणां च कृते व्याकरणस्य आवश्यकता तावत् तीव्रैव वर्तते। एवञ्च अस्मदीयपरम्परायामपि व्याकरणस्य विशिष्टं प्रामुख्यं दत्तमेव। एवञ्च पाणिनीयं महाशास्त्रं सर्वशास्त्रोपकारकम् इति प्रसिद्धं। व्याकरणमेव च प्रधानं हि षट्सु अङ्गेषु व्याकरणं प्रधाने हि कृतो यत्नः फलवान् भवति इत्याह पतञ्जलिः महाभाष्यकारः। एवञ्च छन्दः पादौ तु वेदस्य मुखं व्याकरणं स्मृति इति मुखमिव मुख्यम् अङ्गं षट्सु वेदाङ्गेषु व्याकरणम्। एवञ्च पाणिनीयं व्याकरणं तावत् पाश्चात्यैः अपि तत्र सम्यक् प्रशंसितमेव। तत्र ब्लूमफील्ड् इत्याख्यः पाणिनीयस् ग्रामर् इस् ए मान्युमेण्ट् आफ् ह्यूमन् इण्टेलिजेन्स् इत्येव उक्तवान्। एवञ्च एषु दिवसेषु सञ्चाल्यमान संशोधनक्रमेषु काचन वी.के. पीटर्सेन् इति सा तावत् केवलं माहेश्वरसूत्राणाम् अध्ययनं सम्यक् कृत्वा गणितरीत्या अपि तत्र अत्यन्तं महत्सौष्ठवं वर्तते इति गणितरीत्या सा प्रतिपादितवती। एवञ्च अतोपि संक्षिप्ततरं वक्तुं केनापि नैव पार्यते इत्यपि सा साधितवती इत्युक्ते कीदृशं तस्य कीदृशी सूक्ष्मेक्षिका पाणिनेः महर्षेः इति ज्ञातुं शक्यते। एवञ्च तत्र सुभाषितमेकं वर्तते, यद्यपि बहु नाधीशे तथापि पठ पुत्र व्याकरणं सकलशकलो माभूत् स्वजनः सकृत् शकृत् इति। तत्र सकलः इत्युक्ते पूर्णः इत्यर्थः, शकलः नाम भागः अंशः। यदि पूर्णः भागताम् आपद्यते तर्हि महान् खेदस्य विषयः। एवञ्च स्वजनः यदि श्वजनः इति निरूप्यते स च खेदस्य महत्तरमास्पदम्। एवञ्च सकृत् इत्यस्य एकवारम् इत्यर्थः, शकृत् इत्यस्य पुरुषोऽर्थः। तस्मात् शसयोः यदि भेदः क्रियते तर्हि कीदृशी आपत्तिः इति ज्ञायते। एवञ्च व्याकरणानभिज्ञः कश्चन नैयायिकः आह
अस्माकूणां तार्किकेषाम् अर्थरी न तु शब्दनी इति तत्र प्रतिपदमपि दोषभूयिष्ठमेव तत्र लक्ष्यते। अस्माकम् इति वक्तव्ये अस्माकूणाम् इति, तार्किकाणाम् इति वक्तव्ये तार्किकेषाम् इति, शब्दे इति वक्तव्ये शब्दरी इति, अर्थे इति वक्तव्ये अर्थनी इति महती अनर्थपरम्परा एषा सत्यम्। एवमेव नैकानि वचनानि व्याकरणस्य प्रामुख्यं दर्शयन्ति। एवञ्च पाणिनिरपि लाहोर् स्थाने आसीदिति श्रूयते। तस्य ग्रामस्य नाम सलातुर इति, तदेव हलाथुर इति, पश्चात् हलाहुर इति, पश्चाच्च लाहुर इति सञ्जातमिति भाषाविदः वदन्ति। एवञ्च पाणिनिना निरूपिताः विषयाः केवलं संस्कृतसम्बद्धाः इत्येव न कल्पनीयं, नैव तथा चिन्तनीयं। सर्वभाषान्वयिनः विषयाः अत्र बहुकृत्वः बहुषु स्थलेषु निरूपिताः। साधारणेन व्याकरणमित्युक्ते आरम्भे सन्धिसमासस्मरणमेव भवति। तत्र सन्धिः इत्यपि केवलं संस्कृतभाषाविशिष्टम् इत्येव नैव चिन्तनीयम्। चैनीस् भाषायां तावत् तत्र बहुत्र सन्धिप्रकाराः भवन्ति, यूरोपीयभाषासु अपि सन्धिप्रकाराः वर्तन्ते। अत एव सन्धि विषयकाः ग्रन्थाः बहवः येषु दिवसेषु आगतं वैदेशिकभाषाः अधिकृत्य। तस्मात् सन्धिविषयकम् अध्ययनम् अत्यन्तं मुख्यमेव भवति। एवञ्च तत् भवद्भिः तादृशाः कथाः श्रुताः एव स्युः। यथा मोदकैस्ताडय इत्युक्ते उदकेन मा ताडय इति अभिप्रायेण उक्ते सः राजा स्वपत्नीं मोदकैः सा ताडनम् अपेक्षते इति मोदकान् आनायितवान् इति कथा श्रूयते किल। तत्र मा उदकैः इत्यत्र सन्धिः जातः। तदनभिज्ञः सः एवम् उक्तवान् इति। एवञ्च शब्दरूप अपरिज्ञाने दधिमानय इत्युक्ते किं दधिमानय इति दोषपूर्णं वदति इत्युक्ते तत्र कथञ्चित् तस्य समर्थनं दधि मा आनय इत्युक्त्वा तत्रापि सन्धिविशेषं किमपि दर्शयित्वा तत्र समस्या परिहृता। एवञ्च कश्चन श्लोकः वर्तते, पानीयं पातुमिच्छामि त्वत्तः कमललोचने यदि दास्यसि नेच्छामि नो दास्यसि पिबाम्यहम् इति। तत्र सः पानीयं पातुमिच्छति, त्वत्तः कमललोचने इति प्रियां प्रति तस्य वाक्यम्। एवञ्च यदि दास्यसि नेच्छामि, यदि प्रयच्छसि चेत् नाहम् इच्छामि, नो दास्यसि यदि न प्रयच्छसि चेत् पिबाम्यहम् इति उक्ते विरोधः तत्र लक्ष्यते। परन्तु केवलं विरोधाभासः सः, तत्र विरोधः नास्ति। यदि दासी असि नेच्छामि, नो दासी असि पिबाम्यहम् इति तत्र दास्यसि इत्यस्य सन्धिविच्छेदेन तत्र क्लमः परिहृतः इति तत्र वेदनीयम्। एवञ्च केषुचित् प्रसङ्गेषु विरुद्धार्थ कल्पनमपि सन्धिनिमित्तिकेन सम्भविष्यति। यथा भगवद्गीतायाम् एतद्वाक्यं वर्तते, नरके नियतं वासः भवति इत्यनुशुश्रुमा इति। तत्र अवग्रहः अस्ति वा नास्ति वा इति कृत्वा तस्य अर्थान्तरमेव सम्भवेत्। नरके अनियतं वासः वा नरके नियतं वासः इति वा इति सन्देहः सञ्जायेत। उभयतापि तत्र गतिरस्ति, परन्तु ईदृशाः सन्देहाः सम्भवन्ति। एवञ्च नमोद्वैततत्त्वाय मुक्तिप्रदाय इत्युक्ते तत्र मुक्तिप्रदं तत्त्वम् अद्वैततत्त्वं वा द्वैततत्त्वं वा न ज्ञायते। तस्मात् तत्र अवग्रहः चिह्नं तत्र भवति वा न वा इति सन्देहः। एवञ्च इतोपि क्लिष्टप्रसङ्गः, कुर्वन् नाप्नोति किल्बिषम् इत्युक्ते कुर्वन्
आप्नोति किल्बिषम् इति वा कुर्वन् न आप्नोति किल्बिषम् इति वा संशयः भवति। उभयथापि तत्र व्याकरणदृष्ट्या तत् साधु भवति, परन्तु सन्दर्भानुसारं तत्र कं विषयम् अधिकृत्य वदन्नस्ति कविः भगवान् कृष्णः वा इति तत् परिशील्य तत् चिन्तनीयम्। एवञ्च येषु सर्वेषु सन्दर्भेषु सन्धिकृता समस्या कीदृशी इति किञ्चित् दर्शितं मया। एवञ्च आङ्ग्लभाषायामपि सन्धिरस्ति इति निरूपयितुं शक्यते। तत्र लोपसन्धेः उदाहरणं नो प्लस् वन् इक्वल्स् नन् इति उच्यते चेत् तत्र एकस्य ओकारस्य लोपः सञ्जातः इति लोपसन्धेः इदम् उदाहरणं भविष्यति। अन्यान्यपि उदाहरणानि आङ्ग्लभाषाविद्भिरेव सन्धिनिमित्तकानि इति दर्शितानि सन्ति। उदाहरणार्थम् एम् एयम् इत्यस्य एम् इति उच्चारणं भवति, परन्तु वाक्ये ऐ एम् ग्लाड् इत्यस्य ऐ एम् ग्लाड् इति वदामः, तत्रापि सन्धिनिमित्तकः एव अत्र संक्षेपः इति आङ्ग्लीयाः वदन्ति। एवञ्च THED इति पदमस्ति किल, तस्य उच्चारणमपि तदा तदा भिद्यते। उदाहरणार्थं दि मैन् इत्यत्र THE इत्यस्य उच्चारणम् अन्यत्। एवञ्च द ओल्ड् मैन् इति यदा वदामः तत्र दि इत्यस्य द इत्येवं सञ्जातम्। एतच्च सन्धिनिमित्तको अयं व्यत्यासः इति पाश्चात्याः एव वदन्ति। एवमेव डोण्ट् यू स्पीक् इत्यस्य डोण्ट् यू स्पीक्, डोण्ट् च DONTCH भवति तत् उच्चारणे, तथा भवति इति तैरेव दर्श्यते। एवमेव इदमपि आङ्ग्लभाषायां सन्धित्वेन निरूपयन्ति। ए बुक् इति वदामः, परन्तु एन् एक्साम्पल् इति यदा तत्र उत्तरशब्दः स्वरादिः भवति तत्र ए इत्येतत् एन् इति सञ्जातम् इति एन् एक्साम्पल् इति सन्धिनिमित्तकः अयं। तत्र पूर्वपदम् उत्तरपदं च अनुलक्ष्य एवं व्यत्ययः कृतः इति एवं सन्धिविशेषाः आङ्ग्लभाषायामपि भवन्ति। एवञ्च समासविशेषाः आङ्ग्लभाषायां कथं भवन्ति इति किञ्चिदेव निरूप्य अहं मदीयानि वाक्यानि समापयामि। तत्र संस्कृतभाषायामपि कदाचित् सन्देहः भवेत्। विष्णुवाहनः इत्युक्ते गरुडः इत्यर्थः, मूषकवाहनः इत्यस्य गणेशः इत्यर्थः। किं तर्हि विष्णोः वाहनम् इतिवत् मूषकस्य वाहनं गणेशः भवितुमर्हति वा? तस्मात् अत्र आदिमप्रसङ्गे षष्ठीतत्पुरुषः समासः, उत्तरतर च बहुव्रीहिः समासः इति चिन्तनीयम्। आङ्ग्लभाषायामपि ईदृशसमस्याः बह्व्यः भवन्त्येव। एवञ्च एतद् दृश्यताम्, स्नेक् पाय्सन् इति वदामः तर्हि सर्पस्य विषः इति तत्र अर्थः भवति, परन्तु राट् पाय्सन् इत्युक्ते मूषिकाणां कृते तत् परिहारार्थं यः क्रियते तादृशः विषः इति तत्र अर्थः भवति। एवञ्च डाग् हौस् इत्ययं सप्तमी तत्पुरुषस्य उदाहरणम्। एवं विण्ड् मिल् इत्युक्ते विण्ड् चोदनेन साध्यमानं मिल् इत्युक्त्वा मध्यमपदलोपी समासः इति वक्तव्यं भवति। एवञ्च इतोपि अतिविशेषः इत्युक्ते पिन् ड्राप् सैलेन्स् इति वदामः। तत्र विग्रहवाक्यं तस्य कथं भवति इति बहु चिन्तनीयं भवति। यथा पिन् ड्राप् अपि न श्रूयते तादृश सैलेन्स् इति वक्तव्यं भवति। एवं व्याख्याविशेषम् अपेक्षते तादृशः प्रसङ्गः। एवञ्च ईगल् ऐड् इत्युक्ते सः बहुव्रीहिसमासस्यैव उदाहरणं। वैट् कालर् जाब् इति वदामः, तदपि बहुव्रीहिसमासस्यैव उदाहरणम्। एवञ्च अत्र पश्यन्तु, हार्स् डाक्टर् इति वदामः, लेडी डाक्टर् इति वदामः। तर्हि तत्र केवलं रूपसादृश्यमस्त्येव, तावन्मात्रमेव, परन्तु विग्रहे तावत् भिन्ना रीतिः तत्र अपेक्षते। तत्र हार्स् डाक्टर् इति षष्ठी तत्पुरुषं तत्र आश्रित्य तत्र विग्रहवाक्यं वदामः, परन्तु लेडी डाक्टर् इत्युक्ते
लेडी च डाक्टर् च इति कर्मधारयसमासं तत्र कृत्वा वक्तव्यं भवति। एवं ब्लाक् बोर्ड् इत्यस्यापि ब्लाक् च तत् बोर्ड् च इति उक्त्वा तत्र नयनं कर्तव्यं भवति। एवञ्च क्रिमिनल् लायर् इत्युक्ते कीदृशं विग्रहवाक्यं तत्र इति तत्र क्रिमिनल् ला विषये लायर् इति वा तत्र षष्ठीतत्पुरुषः षष्ठीतत्पुरुषं वा सप्तमीतत्पुरुषं वा आश्रित्य विग्रहवाक्यं वक्तव्यम् उत कर्मधारयं क्रिमिनल् च असौ लायर् च इति लायर् एव क्रिमिनल् सञ्जातः इत्युक्ते तर्हि कर्मधारयसमासः वा इति चिन्तनीयं भवति। एवञ्च गर्ल् फ्रेण्ड् बाय् फ्रेण्ड् इत्यादीनि उदाहरणानि तावत् कर्मधारयसमासस्यैव उदाहरणानि भवन्ति। मनी आर्डर् इत्युक्ते तत्र चतुर्थी तत्पुरुषस्य उदाहरणं सम्पद्येत। कार् आक्सिडेण्ट् फैर् आक्सिडेण्ट् इत्यादिकं भवति। एवं अत्र संस्कृतव्याकरणे ये विषयाः प्रस्तुताः तादृशाः विषयाः सर्वासु भाषासु अल्पेन प्रकारेण वा बहुना वा तत्र भवन्ति एव। अयमेव भेदः यत् संस्कृते तावत् सर्वेषां विषये सम्यक् अध्ययनं कृतं सूक्ष्मेक्षिकया तस्य निरूपणं कृतम् एवञ्च तस्य स्पष्टीकरणमपि कृतं तद्विषये चर्चा अपि बहुविः विहिता इति एभिः प्रकारैः संस्कृतभाषायाः औत्तम्यम् औत्कृष्ट्यञ्च वर्तते। श्रीमत्या सौम्यया सूचितं मध्ये मध्ये आङ्ग्लभाषा अपि प्रयोजनीया इति परन्तु मया आङ्ग्लवाक्यानि नोच्चारितानि केवलम् आङ्ग्लानि उदाहरणानि दत्तानि परन्तु तानि सर्वाणि उपयुक्तान्येव इति मन्ये। एवञ्च भाषाविषये कीदृश्यसमस्याः सञ्जायन्ते तत्र सर्वत्र व्याकरणस्य व्यापारः कथं भवति कथं विना व्याकरणम् अत्र कुत्रापि परिहारः नैव लभ्यते तद्विषये व्यवस्थितम् अध्ययनं कथं विधेयम् इति केवलं निदर्शयितुं कानिचन उदाहरणानि मया आङ्ग्लभाषया अपि समुच्चित्य प्रत्तानि भवतां पुरतः। एवञ्च आदौ सौम्यया मद्विषये यदुक्तं तच्च उत्प्रेक्षाभरितं वा अतिशयोक्तिभरितं वा इति विचिन्त्य मया उक्तेषु वचनेषु यानि कानिचन व्याकरण असाधुत्वानि यदि दृष्टानि तर्हि तानि अवश्यं सूचनीयानि इति उक्त्वा मदीयम् अल्पं भाषणं तत्र समापयामि। मन्ये किञ्चिदिव तत्र औचित्यपूर्णं वा भवताम् उपयोगाय कल्पते इति वा मत्वा अहं विरमामि। तत्र व्योमसंस्कृतपाठशाला उत्तमं कार्यं कुर्वती अस्ति इति तद्विषये महान् मम सन्तोषः इत्युक्त्वा विरमामि। नमः सर्वेभ्यः। ईषदपि मम वचनेषु अतिशयोक्तिः वा उत्प्रेक्षा वा नास्ति इति सर्वैः ज्ञातमेव। तत्तु पुनः वक्तव्यमपि नास्ति। वस्तुतः अयमेव किं वदामि, यदा कण्णन् महोदयेन सह सम्भाषणं क्रियते कालः कथं गच्छति इत्येव न ज्ञायते। यथा भवद्भिः दृष्टं केवलं संस्कृतमिति न, सर्वत्र गच्छति, सर्वेषु विषयेषु तस्य महत् पाण्डित्यमस्ति। तच्च अत्यन्तं मनोरञ्जकरीत्या हृदयस्पर्शितया सह प्रतिपादयितुं समर्थः अस्ति। वयम् अत्यन्तं धन्याः स्मः। कण्णन् महोदयः अत्र आगत्य अस्माकम् आशीषः दत्तवन्तः, अपि च कथम् अस्माभिः broadening our perspective. I'm sure, I mean, in just 10 minutes, he has given so many insights that probably you would, including me, we would have never thought about. Like how the concepts we are studying are not just Samskrita, that to extend that to various languages, that is one of the key factors of Shastra. You study one thing in depth, but then yatha जले पतितं तैलं सम्यक् वर्धते तथा सर्वमपि अस्माकं मतिं सम्यक् विस्तरयति। तस्य
एवं साक्षात् प्रदर्शनम् अत्यन्तम् अल्पेनैव कालेन महाभागैः कारितं. We're extremely grateful to you, sir. Thank you so much for being here today and for it's so insightful with such a short time. We are really blessed. मामकीनं महद्भाग्यम् इति मन्ये. धन्यवादाः. इदानीं यथा महोदयैः सूचितम्, एतत् श्रुत्वा तु अग्रे पठनस्य आकाङ्क्षा बहुभिः वर्धितं स्यात् इति अहमपि आशासे. So everybody was already very enthusiastic about the class and what next. So I just want to share a couple of things about the next path before we move on to the feedback by some of the students. So one burning question which is being asked by many people, agre kim bhavati katham bhavati iti. Tatra antima pariksha vishaye अन्तिम परीक्षा अग्रिममासे यथा पूर्वमेव सूचितं September 4th Saturday 6 to 9 PM IST. So complete details on how to join कथं तत्र परीक्षा भविष्यति इति अग्रे प्रेषयिष्यते, किन्तु परीक्षा तु सेप्टेम्बर् मासस्य 4थे दिनाङ्के भविष्यति. So this is the main slot for the exam. यदि केनापि कारणेन तस्मिन् दिने उपस्थातुं न शक्यते तर्हि पुनः एकः अपरः अवकाशः अपि दीयते. But please note the main slot is on 4th September. If you have a genuine reason, मह्यं पत्रं विलिख्य अनुमतिं प्राप्य अग्रिम शनिवासरे सेप्टेम्बर् मासस्य 11 दिनाङ्के अपि लेखितुं शक्यते. यदि 4th दिनाङ्के केनापि महता कारणेन न शक्यते. So the main exam is on 4th September. यदि अत्र आहत्य 60% लभ्यते. So for the course certificate and the next level, so we are starting the next level very soon. So for automatic admission to that, you have to score 60% combined with all the 4 components, or there is another option. If you have not been able to write the midterm or take the tests for any reason, there is an option where you can still gain admission to the next level if you score 80% in the final exam. I will give more details about these. किन्तु अधुना कण्णन् महोदयः तस्य कार्यान्तरवशात् प्रस्थातुम् इच्छति, अतः अस्माकं सर्वेषां पक्षतः तस्मै हार्दं नमस्कारम् एवमेव कृतज्ञतां व्याहर्तुम् इच्छामि. महान्तः धन्यवादाः महोदय. Thank you very much for blessing us with your presence today. So the next part, the Subanta Prakaranam, will start sometime in October or November. We will announce the exact dates later. So this is a brief idea. We will send complete details by email, and we will also notify you in appropriate times. Now I request Venkat Mahodaya to share a few words with us. दृश्यते वा? आम् सर्, दृश्यते, श्रूयते. गुरुरेव गतिः गुरुमेव भजे
गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो ब्रवीमि संस्कृतं वाचा ध्यायामि संस्कृतं हृदा कुर्वे सेवाञ्च कायेन वन्दे संस्कृतमातरम् यो नरः संस्कृतव्योम्नि ह्यालयं रमते मुदा संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। सर्वेभ्यः राम राम राम। सर्वेभ्यः मम नमस्कारान् व्याहृत्य अत्र आगतेभ्यः कण्णन् महोदयेभ्यः मम नतिं समर्प्य अत्र विद्यमान वयोवृद्धेभ्यः ज्ञानवृद्धेभ्यः विद्यावृद्धेभ्यः सर्वेभ्यः मम नमस्कारान् समर्प्य कानिचन वाक्यानि वक्तुं प्रयत्नं करिष्यामि। आदौ तु सौम्यया आदिष्टं, यद्यपि सा मम छात्रा वर्तते, सा उक्तवती इस् मै मेंटर इति। तया आदिष्टं कृपया भवन्तः आदिष्टम् इत्युक्ते प्रीत्या आदिष्टं कृपया भवन्तः आगच्छन्तु, कानिचन वाक्यानि वदन्तु इति सा उक्तवती। प्रप्रथमम् एतादृश शास्त्र कक्षायां यूयं सर्वे अत्र लघुसिद्धान्तकौमुदी ग्रन्थस्य प्रथम सोपानस्य सन्धिपर्यन्तस्य अध्ययनं कृतवन्तः इति मोमुद्यते मे मनः। तत्र कारणं किम् इत्युक्ते भवद्भिः सर्वैः शास्त्राध्ययनं कृतं, शास्त्रप्रवेशः जातः सर्वेषाम् इति अतीव आनन्दम् अनुभवामि। यतोहि एतादृश शास्त्रप्रवेशार्थं मया बहु काठिन्यम् अनुभूतम्। अहं प्रायः 26 वर्षे एव मम शास्त्रप्रवेशं प्राप्तवान्। यूयं सर्वे तत्र कृतपुण्याः, यतोहि एतादृश सौकर्येण शास्त्रप्रवेशं प्राप्तवन्तः इति। कथम् एतस्य शास्त्रानन्दस्य शास्त्रसेवायाः अनुकरणं करणीयम्, अस्माभिः संस्कृत अध्ययनं कथं करणीयम् इति आदौ किञ्चित् उक्त्वा अनन्तरं मम विषयमपि वदामि। तत्र वयं संस्कृत अध्ययनमार्गे कुत्र स्मः? वयं सर्वे इदानीं लघुसिद्धान्तकौमुदीम् अधीतवन्तः। तत्र प्रथमसोपानस्य प्रवेशं कृतवन्तः। यथा सौम्यया उक्तं, तत्र पादमेव अस्माभिः न्यस्तम्। अस्माभिः इतोपि तत्र चलनं वा धावनं वा करणीयं। कथं करणीयम् इति एकवारं चिन्तयामः। So where are we in this journey of Sanskrit learning? तत्र व्योम संस्थया तत्र त्रिस्तरीय संस्कृताध्ययनम्, a model which has three or four steps is what we think that it is a journey which everybody has to undertake. प्रथम सोपाने भाषाध्ययनं भवति, द्वितीय सोपाने ग्रन्थाध्ययनं, तृतीय सोपाने शास्त्राध्ययनं, चतुर्थ सोपाने विनियोग संस्कृतं भवितुम् अर्हति। शास्त्राध्ययने तत्र शास्त्राध्ययनं यदा कुर्मः, किं करणीयम् अस्माभिः? शास्त्राध्ययनकरणसमये ग्रन्थानाम् अध्ययनं त्यक्तव्यं वा, कथं करणीयम् इति चिन्तयामश्चेत् तत्र मन्नार्गुडि राजु शास्त्रिणः वदन्ति, अशिक्षितानां शास्त्राणां काव्याभ्यासो निरर्थकः, अशिक्षितानां काव्यानां शास्त्राभ्यासो निरर्थकः इति। तर्हि ग्रन्थाध्ययनं शास्त्राध्ययनं उभौ अपि अस्माभिः
तत्र शास्त्राध्ययनं कृत्वा किञ्चिदिव पुनः काव्यानाम् अध्ययनं, स्तोत्राणाम् अध्ययनं, पुनः स्तोत्राणाम् अध्ययनं कृत्वा पुनः शास्त्राध्ययनं, पुनः ग्रन्थाध्ययनं, एवमेव अस्माभिः करणीयं भवति इति ज्येष्ठाः कथयन्ति। एवम् अस्माकं व्योमसंस्थायां तु भाषाध्ययनविषये भवन्तः सर्वे जानन्ति, यथा कण्णन् महोदयैः अपि सूचितम्, एतादृश श्रवण संभाषण लेखन कौशलादि तत्र उपकरणानि सन्ति, पाठ्यक्रमाधारित परीक्षाः सन्ति, अनौपचारिक संस्कृत अध्ययनं भविष्यति। विविध संस्था द्वारा चाल्यमान परीक्षासु अस्माभिः अत्रैव अध्ययनं कृत्वा परीक्षा तत्र स्वीकृत्य एवं कर्तुं शक्यते। एवं भाषाध्ययनं किञ्चित् मूलभूत व्याकरणांशानाम् अध्ययनम् अस्माभिः करणीयम्। तदनन्तरं ग्रन्थाध्ययनं, ग्रन्थाध्ययनेषु विविध सोपानानि भवन्ति। श्रवणं, मननं, निदिध्यासनं, व्याकरणविश्लेषणं, ग्रन्थस्य साहित्यिकविश्लेषणं, व्याख्यानस्य अध्ययनं, तत्त्वानुसन्धानं, तत्त्वावगमनम्, एतत् सर्वम् अस्माभिः कर्तुं शक्यते। ग्रन्थानाम् अध्ययनसमये वयं यदा ग्रन्थस्य व्याख्यानस्य अध्ययनं कुर्मः, तत्र तत्त्वावगमनस्य विषये वयं शब्दौचित्यं वा तत्र व्याकरणविश्लेषणं वा कर्तुं गच्छामश्चेत् तदा अस्माभिः ज्ञायते व्याकरणस्य आवश्यकता अत्यन्तं भवति इति। तर्हि व्याकरणाध्ययनं कथं करणीयम् इत्युक्ते आदौ तु प्रवेशग्रन्थाः, प्रक्रियाधारितग्रन्थाः सन्ति। लघुसिद्धान्तकौमुदी, वैयाकरणसिद्धान्तकौमुदी, काशिका, प्रमेयग्रन्थाः सन्ति, प्रौढमनोरमा, लघुशब्देन्दुशेखर, परिभाषेन्दुशेखर, भूषणसार, लघुमञ्जूषा, महाभाष्य, दर्शन आधारित ग्रन्थाः सन्ति, वाक्यपदीयं, महाभाष्य. So this Vyakarana Shastra is divided into 3 levels. An introductory level which consists of introductory texts, an analytical level which consists of advanced texts, which is called Prameya text, and then the philosophical level of the same Vyakarana. Because any Shastra that we study, it has to lead us to moksha. That is why it is called a Shastra. The uddesha of all Shastras is moksha. So this is very important, and we are in this stage where we are studying this LSK or Laghu Siddhanta Kaumudi. Now, for a teacher like Soumya Bhagini, if she is teaching in a class like Laghu Siddhanta Kaumudi, she has undergone all the studies of all these texts. For me to put this slide itself, it took 5 minutes to name these texts itself. So she has undergone all the studies of all these texts in detail, and she has taught most of these texts in Vyoma Pathashala also. We have her lessons in Bhushanasara, Laghu Manjusha, Praudha Manorama inside our Vyoma portal itself, along with Siddhanta Kaumudi. So such is the fortune that we are all having. Vayam sarve krita punyaha tatra etadrisha रीत्या in a structured way. We are learning the Vyakarana in a structured way, and the Shastra in a structured way, and we are getting to know we are getting the pravesha of the Shastra. This is not an ordinary thing. Tatra yada aham arambham kritavan, aham yada mama gurunam savidhe gatavan, gatva prishtavan, kripaya shastram pathayantu इति यदा पृष्टवान् ते उक्तवन्तः भवान् किं कुर्वन् अस्ति? अहं तन्त्रज्ञः अस्मि, इंजिनियर् अस्मि, अहं कार्यं कुर्वन् अस्मि, अहं पठन् अस्मि इति यदा उक्तवान् ते सर्वे उक्तवन्तः एतत् त्यक्त्वा आगच्छति चेत् वयं पाठयामः, अत्र आगच्छतु, come to this college after leaving all your
other works and give time for Shastra, then we will be able to teach you. That is what the gurus who taught me told when I wanted to learn the same Shastra. So it was a great struggle. I had to leave all my jobs and go and study the Shastra from those gurus. Because at that time, in the year 2003 or 2004, we didn't have these facilities of an online teaching, e-learning, and these kind of teachers with all multi-talented teachers like Soumya, using slides and presenting it in a nice way. These kind of facilities were not there at that time. So we are very fortunate. This group is very fortunate that we are learning these kind of Shastras from which she has learned it in an authentic way by being with the Guru and through the Shastra colleges. And we have learned it from the Shastra colleges. And we are trying to present this in the most modern way to the people here who are learning. So what is the request? The request is, when we should at least study one grantha like LSK, which is one Shastra grantha fully. Let us not stop at this level. Aha, this is a valedictory function. Nice, I have got nice marks in the first level. Let me see if I can do the second level later. Please don't think like that. We have to do at least one text in this entire Vyakarana Shastra, and which is it's a very primary and a preliminary text. What does this Laghu Siddhanta Kaumudi does? It gives you a Paninian Pravesha. It helps to understand the broad and the deep thinking of our ancient rishis and munis. So it helps you to go deeper into the Shastra, just like how Kanan Mahodaya explained how it is universal. And we can understand the spiritual text when you read the Yada Tattvagamanam Asmabhihi Kartavyam, Yada Tatra Shankara Bhashyam va Vishnu Sahasranama Bhashyam va Yada Patamaha, Tada Pratikam Svikritya Patitumeva na Shaknumaha, Yadi Vyakaranasya Abhyasah bhavati chet, Tada Vayam Samyagritya Adhyayanam Kartum Shaknumaha iti Bhati. Ideally, we have to study the Vyakarana fully and study other Shastras. Prathame Vidvamso Vyakarana. That is what our ancient Shastragya's used to do. They used to study Vyakarana first, then go for Tarka, then go for Mimamsa, and then go for Advaita Vedanta, Vishishta Advaita Vedanta. This is the path they used to follow. Now, all of us, because of lack of time, because of various priorities, various circumstances, the resource constraints, sort of constraints we have within us, and we are unable to study the Shastra. At least we have to study one grantha like Laghu Siddhanta Kaumudi fully. This is my first request, and this is my first appeal to the audience here. Please continue the study of this grantha fully. If possible, study this grantha and then go to other Shastras like Advaita Vedanta. Or if you're already studying Advaita Vedanta, please understand this fully, so that your study of Advaita Vedanta, or your study of Natya Shastra, or your study of Dikshitar Kritis, or your study of Kavya Adhyanam or Stotra Adhyanam or Ramayana Adhyanam or Bhagavata Adhyanam or Krishna Lila Tarangini Adhyanam, everything will be very fruitful when you study this. How we can help ourselves? We have to learn what is taught in the class thoroughly. We have to get Siddhi of the Ashtadhyayi Sutras and the Laghu Siddhanta Kaumudi, what has been taught and what is going to be taught. Make sure we know Sanskrit grammar and basics very well. See, many of us have entered through an entrance exam, etc. But do we know the basics of Sandhi, basics of Samasa, etc.? Do we know the basics very well? Are we able to teach to at least a high school student in a very nice way, having come to this stage of learning the Shastra? Can we apply the rules of Sandhi or do a Parayanam of Ramayana Grantha or a Bhagavata Grantha or any other Grantha and split the Sandhis in those Granthas? Can we apply the knowledge that we have learned in the Shastra to our Granthas? How much we know about it? Let us try to help ourselves by trying to master this properly.
We should be true students of Vyoma and Soumyaji. That is, we should not be the Pallava Grahinaha. As Kannan Mahodaya said, we should definitely go into the depth and understand the true depth of the thinking behind these Shastras and what our ancient Acharyas and our Gurus have told. Soumyaji has been a very in-depth learner and a student. She is a deep dive analyst. I am sure there are many people, as she describes, as she was telling the course statistics, I can assume what kind of questions would have been there in the classes. I also saw some of the videos. There were people having learned Mahabhashya and asking some questions and linking this basic course to a Mahabhashya Grantha or some advanced Granthas. There were people asking basic questions. There were people asking intermediate, the right level of questions. So you understood how Soumyaji handled all of you. It is because of her true Guru Bhakti and her depth in the knowledge. We should also try to get the same depth in the knowledge. That is what I request all of you. It is not surface knowledge which is going to help us. In nowhere you can see that 75 classes have been held for a Grantha like Laghu Siddhanta Kaumudi, and that too we have finished only Sandhi Prakaran. It is not heard anywhere. Laghu Siddhanta Kaumudi is completed, full Grantha is completed in so many number of classes for the sake of syllabus completion in universities and other places. That is not the way I think Vyoma wants to cover, and Vyoma wants other learners to learn. We want people to deep dive into the Shastra and learn it properly. The most important thing that we all have to do, first things first, Stephen Covey, qualifying for the second round of the class through merit. Whatever Soumya standards are there, we just have to adhere to it and quickly do that. Asmabhihi etat karyam tu karaniyameva. What else we can do? You can refer Vyoma courses, products to as many people as possible. You can contribute and build this so-called temple of learning that we are trying to build in the online world. All these Seva metrics has already been told by Kannanji. You can also contribute through donations. I see that many people have already contributed. And again, this is to continue this chakra, this wheel of courses and other things. Nothing as Guru Dakshina or something. Soumyaji doesn't take 1 rupee as Guru Dakshina. And neither she has asked for it. This is to run this organization called Vyoma and to have this, make this self-sustainable, and to make sure that many Sanskrit scholars are supported through this initiative. So all of you know about Vyoma. You can donate. If you are in India, you can donate through our website. If you are in USA, you can donate through vyomausa.org. So any questions, you can write to us at support@vyomalabs.in. So most important is to learn this properly and to continue the learning and make sure you complete the learning of one Vyakarana Grantha, one Shastra Grantha fully, and then get into the depth of other things that you want to pursue. Once again, I thank Soumyaji for having so much of patience in dealing with the questions of the students and conducting this course in the most professional way. See, we have a competition between us. I will do a course, I will have some points, she will share the good points from my course, and she will do the course in a better way. Then again, I get to know, I learn from her and try to better that. And this time the course was amazing, especially the kind of projects, the kind of involvement, the kind of engagement, the kind of examples, the kind of see, while teaching Kaumudi, she not only brought Kaumudi, Laghu's Kaumudi aspects, she brought Kaumudi aspects, she brought other things which are useful for Grantha-dhyanam, and such a teacher, such a way of bringing together this entire thing is something very, very astonishing, and it can happen only by Guru Kripa and extreme humility and her Guru Bhakti and her in-depth learning. I on behalf of Vyoma team and all the Gurus and the Devatas and all of you, I pray God that Vyoma, that Soumya
takes a maximum number of courses like this, and she has more time to devote and can teach all the things that she wants to teach as long as she wants to teach, and continue this journey for long. Dhanyavada, and experience the Ananda for herself and others. I also want to thank Sharada Krishnamurthy, who has been an extremely good support in doing the classes when Soumya was not well and she had some tough situations. Sharada was balancing and she was maintaining the class. The commitment, the ownership, as Soumya put, that this entire team has is something phenomenal. And what else I can do? I can only say, I can only do namaskarams to all of you and say that you have been a part of the growth path of Vyoma. Today we will not be, today we are saying Vyoma is this, that, and other things, but we would not be where we are today if for your support. So it is your support only, and which has made us come till here. Thank you very much for this opportunity, and I hope all of you will continue learning of this Grantha and complete this Grantha, and we have a grand function where we see each one of you completing this Grantha. Thank you. Thank you so much, sir. I really don't know what to say. If something has happened well, it is purely due to your guidance and constant support. So thank you very much.